श्रीगुरभ्यो नम ओं श्रीमात्रे नम हरी ओम अथ श्री ओम। श्यामला देवी श्रीश्यामेवीस्त्रोत्र जय मातर अक्षी, जय संगीतमात जय मातंगी चंडाली मधुपात्रिके नमस्तेस्तु महादेवि नमो भगवतीश्वरि नमस्तेस्तु जगन्मातर्जयशङ्करवल्लभे जय त्वं श्यामलादेवि शुकश्यामे नमोऽस्तु ते महास्यामे महारामे जय सर्वमनोहरे जयनीलोत्पलप्रख्ये जयसर्ववशङ्करे जय त्वजात्वसंस्तुत्ये लघुश्यामे नमोऽस्तु ते नमो नमस्ते रक्ताक्षि जय त्वं मदशालिने जय मातर्महालक्ष्मिवागीश्वरि नमोऽस्तु ते नम इन्द्रादिसंस्तुत्ये नमो ब्रह्मादिपूजिते नमो मरकतप्रख्ये शङ्खकुण्डलशोभिते जय त्वं जगदीशानि लोकमोहिनिते नमः नमस्ते महाकृष्णे नमो विश्वेशवल्लभे महेश्वरि नमस्ते स्तुनीलाम्बरसमन्विते नमः कल्याणि कृष्णाङ्गि नमस्ते परमेश्वरि महादेवप्रियकरि नमः सर्ववशङ्करि महासौभाग्यदेन्दृणां कदम्बवनवासिनि जयसङ्गीतरसिके वीणा हस्ति नमोऽस्तु ते जनमोहिनी वन्देत्वां ब्रह्म विष्णु शिवात्मिके वाग्वादिनि नमस्तुभ्यं सर्वविद्या प्रदे नमस्ते कुलदेवीसि नमो नारी वसंकरी अनिमादि गुणाधारि जय नीलाद्रि सन्निभे शंख पद्मादि संयुक्ते सिद्धि देत्वां भजामिहं जय रषांगी वरांगी हम दी वंदे योगी वंदे जयलोकवशंक सर्वालंकार संयुक्त नमस्तुभ्यधीश्वरी सर्गपालन संहारे हेतुभूते सनातनी जय मातंगतनये जय नीलोत्पल प्रभे भजे चक्रादिवन्द्ये त्वां जय त्वं भुवनेश्वरी जय त्वं सर्वभक्तानां सकलाभीष्टदायिनि जय त्वं सर्वभक्ताङ्गी भक्ता अशुभविनाशिनी महाविद्ये नमस्तुभ्यं सिद्धलक्ष्मी नमोऽस्तु ते ब्रह्मविष्णुशिवस्तुत्ये भक्तानां सर्वकामदे मातङ्गीश्वरवन्द्ये त्वां प्रसीद मम सर्वदा इत्येतच्छ्यामलास्तोत्रं सर्वकामसमृद्धिदं शुद्धात्मा प्रजपेद्यस्तु नित्यमेकाग्रमानसः सलभेत् सकलान् कामान् वशीकुर्या शीघ्रं दासा भवन्त्यस्य देवा योगीश्वरादयः ब्रह्म भूर्वस्यद्यप्सरसामव्ययो मदनो भवेत द्रपाश्च मर्त्या सर्वेस्य सदा दासा भवन्ति हि लभे दष्ट गुणैश्वर्यं दारिद्र्येण विमुच्यते शङ्खादिनिधयो द्वारस्था सानिध्यं परयुपासते याचस्ते सर्वशास्त्रानि सर्व विद्यानिधिर्भवेत विमुक्तः सकलापद्भिर्लभे सम्पत्तिमुत्तमां महापापोपपापौघैः शशीघ्रमुच्यते नरः जातिस्मरत्वमाप्नोति ब्रह्मज्ञानमनुत्तमं सदाशिवत्वमाप्नोति सोऽन्तेनात्र विचारणा इति श्रीश्यामलास्तोत्रम् हरिः ॐ तत्सत्